ஸ்ரீமத்பாகவத மகாபுராணம் மூன்றாவது ஸ்கந்தம் அத்தியாயம் 25. ஸ்ரீமத்பாகவத மகாபுராணம் third skanda chapter 25. Chapter 25 to chapter 33 கபில கீதை. கபிலர் தாயாருக்கு பக்தியோக பெருமையை கூறுதல். ஷௌனக உவாச்ச கபிலஸ்தத்வ சங்க்யாதா பகவானாத்மமாயயா जातस्वयमजः साक्षात् आत्मप्रज्ञप्तये नृणां न ह्यस्य वर्ष्मणः पुंसां वरिं न सर्वयोगिनां विश्रुतौ श्रुतदेवस्य भूरि तृप्यन्ति मे सवः यद्यद्विधत्ते भगवान् स्वच्छन्दात्मात्ममायया तानि मे श्रद्धधानस्य कीर्तन्यान्यनुकीर्तय. सूत उवाच द्वैपायन सकस्त्वेवं मैत्रेयो भगवांस्तथा प्राहेधं विदुरं प्रीत आन्वीक्षिक्यां प्रचोदितः. उवाच पितरी प्रस्थितेरन्यं मातुः प्रियचिकीर्षया तस्मिन् बिन्दुस्सरेवात्सीद् भगवान् कपिलः किलः तमासीनमकर्माणं तत्त्वमार्गाग्रदर्शनं स्वसुतं देवहूत्याः धातु संस्मरतीव च. देवहूतिरुवाच निर्विण्णानितरां भूमन् अस्थिन्द्रियतर्षणात् येन सम्भाव्यमानेन प्रपन्नान्धं तमः प्रभो तस्य त्वं तमसोऽन्धस्य दुष्पारयाद्यपारगं सच्चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात्. य आद्यो भगवान् पुंसाम् ईश्वरो वै भवान् किल लोकस्य तमसान्धस्य चक्षुसूर्य इवोदितः. अथ मे देव सम्मोहम् अपाक्रष्टुं त्वमर्हसि योऽवग्रहोऽहं मतेतीत्येत् तस्मिन् योजितस्त्वया तं त्वागताहं शरणं शरण्यं स्वभृत्य संसारतरो कुठारं जिज्ञासयाहं प्रकृते पुरुषस्य नमामि सद्धर्मविधां वरिष्ठं. मैत्रेय उवाच इति स्वमाधुर्निरवध्यमीप्सितं निशम्य पुंसाम् अपवर्गवर्धनं धियाभिनन्द्यात्मवतां सतां गतिः बभाष ईषत् स्मितशोभिताननः. श्रीभगवानुवाच योग आध्यात्मिकः पुंसां मतो निःश्रेयसाय मे अत्यन्तोपरतिर्यत्र दुःखस्य च सुखस्य च तमिमं ते प्रवक्ष्यामि यमवोचं पुराणगे ऋषीणां श्रोतुकामानां योगं सर्वाङ्गनैपुणं चेतः खल्वस्य बन्धाय मुक्तये चात्मनो मतं गुणेषु सक्तं बन्धाय रतं वा पुंसि मुक्तये अहं ममाभिमानोत्नैः कामलोभादिभिर्मलैः वीतं यदा मनः शुद्धं मधुकमः सुखं समं तदा पुरुष आत्मानं केवलं प्रकृते परं निरन्तरं स्वयं ज्योतिरणिमानमखण्डितं ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्यत्युदासीनं प्रकृतिं च हतौजसं न युज्यमानया भक्त्या भगवत् अखिलात्मनि सदृशोऽस्ति शिवपन्था
योगिनां ब्रह्मसिद्धये सङ्गमजरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृतो मोक्षद्वारमपावृतम् तितिक्षवः कारुणिका सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्ता साधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढां मत्कृते त्यक्तकर्माणस्त्यक्तस्वजनबान्धवाः मदाश्रया कथामृष्टा शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापा नैतात्मद्गतचेतसः त एते साधव साध्वी सर्वसङ्गविवर्जिताः सङ्गस्तेष्वतते प्रात्यः सङ्गदोषः हराहिते सतां प्रसङ्गान्मम वीर्यसंविदो भवन्ति हृत्कर्णरसायना कथाः तज्जोषनादाश्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुग्रहमिष्यति भक्त्या भुमान् जातविराग ऐन्द्रियाद् दृष्टश्रुतान्मद्रचनानुचिन्तया चित्तस्य यत्तो ग्रहणे योगयुक्तो यदिष्यते ऋजुभिर्योगमार्गैः असेवयायं प्रकृतेर्गुणानां ज्ञानेन वैराग्यविजृम्भितेन योगेन मय्यर्पितया च भक्त्या मां प्रत्यगात्मानमिहावरुन्धे देवहूतिरुवाच काचित्त्वय्युचिता भक्ति गीतृषी मम गोचरा यया पदं ते निर्वाणम् अञ्जसान्वाष्णवा अहं यो योगो भगवद्भानो निर्वाणत्वंस्त्वयोधितः गीतृषः कति साङ्घानि यतस्तत्त्वावबोधनम् तदेतन्मे विजानीहि यथाहं मन्दधीर्हरे सुखं बुद्ध्येय दुर्बोधं योषा भवदनुग्रहात् मैत्रेय उवाच विदित्वार्तं कपिलो मातुरित्थं जातस्नेहो यत्र तन्वाभिजातः तत्त्वाम्नायं यत्प्रवदन्ति साङ्ख्यं प्रोवाच वै भक्तिवितानयोगम् श्रीभगवानुवाच देवानां गुणलिङ्गानाम् अनुश्रविककर्मणां सत्त्व एवैकमनसो वृत्ति स्वाभाविकी तु या अनिमित्ता भागवती भक्ति सिद्धिर्घरीयसी जरयत्याशु या कोशं निगीर्णम् अनलो यथा नैकात्मता मे स्पृहयन्ति केचिन् मत्पादसेवाभिरता मदीहाः येऽन्योन्यतो भागवता प्रसज्य स भाजयन्ते मम पौरुषाणि पश्यन्ति ते मे रुचिना यम्बसन्तः प्रसन्नवक्त्रारुणलोचनानि रूपाणि दिव्यानि वरप्रदानि साकं वाचं स्पृहणीयां वदन्ति तैर्दर्शनीया वयवैरुधार विलासहासेक्षितवामसूक्तैः हृतात्मनो हृतप्राणांश्च भक्तिरनिच्छतो मे गतिमन्वीं प्रयुङ्क्ते अथो विभूतिं मम मायाविनस्ताम् ऐश्वर्यमष्टाङ्गमनुप्रवृत्तम् श्रियं भागवतीं वा स्पृहयन्ति भद्रां परस्य मे देष्णुवते तु लोके
न कर्हि चिन्मत्परा शान्तरूपे नङ्क्ष्यन्ति नो मे निमिषो लेडिहेतिः येषामहं प्रिय आत्मा सुतश्च सखा गुरुसुहृदो दैवमिष्टम् इमं लोकं तथैवाम् उमात्मानम् उभयायिनम् आत्मानमनुयेचेह ये राय पशवो गृहाः विसृज्य सर्वानन्यांश्च मामेवं विश्वतो मुखं भजन्त्यनन्यया भक्त्या तान् मृत्योरतिपारये नान्यत्र मद्भगवतः प्रधानपुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयाद्वातिवातोऽयं सूर्यस्तपति मद्भयात् वर्षतीन्द्रो दहत्यग्निर्मृत्युश्चरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलं ते प्रविशन्त्यः कुतो भयम् एतावानेव लोकेऽस्मिन् पुंसां निःश्रेयसोऽधयः तीव्रेण भक्तियोगेन मनोमय्यर्पितं स्थिरम्. ஸ்ரீமத்பாகவத மகாபுராணம் 3வது ஸ்கந்தத்தில் 25வது அத்தியாயம் சம்பூர்ணம். கோபிகா ஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா நாராயண அகில குரு பகவன் நமஸ்தே.